ॐ भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनूभिः विषेमदेवहितैर्यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्ताक्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनूभिः विषेमदेवहितैर्यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सह संशस्करद्धिया वायुवस्वारश्मिपतयः मरीचात्मानो अद्रुहः देवीर्भुवनसुवरीः पुत्रवत्वाय मे सुता महानाम्नीर्महामानाः महसो महसस्वः देवी पर्जन्यसुवरीः पुत्रवत्वाय मे सुताम् अपासुष्णिमपारक्षः अपासुष्णिमपारघम् अपा आघ्रामपचावर्तिम् अपदेवीरितोहिता वज्रं देवीरजितागुश्च भुवनं देवसुवरीः आदित्यानदितिं देवीं योनिनोर्ध्वमुदीशत शिवानस्यन्तमा भवन्तु दिव्या आपवोषधयः सुमृडीका सरस्वती महादेव्योमसन्दृशी स्मृतिप्रत्यक्षमैतिह्यम् अनुमानश्चतुष्टयम् एतैरादित्यमण्डलं सर्वैरेव विदास्यते सूर्यो मरीचिमादत्ते सर्वस्माद्भुवनादधि तस्यापाकविशेषेण स्मृतं कालविशेषणं न धीव प्रभवात् काचितो अक्षय्या स्यन्दते यदा तान्नद्योऽभिसमायन्ति सोरुस्सती न निवर्तते एवन्नानासमुत्थानाः कालाः संवत्सरगस्रिताः अनुजश्च महसश्च सर्वे समवयन्त्रितं सतैः सर्वैः समाविष्टः ऊरुः सन्न निवर्तते अधिसंवत्सरं विद्यातु तदेव लक्षणे अणुभिश्च महद्भिश्च समारूढप्रदृश्यते संवत्सरप्रत्यक्षेण नादिसत्त्वप्रदृश्यते पठरो विक्लितः पिङ्गः एतद्वरुणलक्षणं यत्रैतदुपदृश्यते सहस्रं तत्र नीयते एकगुं शिशिरो नानामुखे एकगुं हि शिरो नानामुखे कृत्स्नं तदृतलक्षणम् उभयतः सप्तेन्द्रियाणि जल्पितन्त्वेव दिह्यते शुक्लकृष्णे संवत्सरस्य दक्षिणवामयोः प्रास्वयोः तस्यैषा भवति शुक्रन्ते अन्यद्यजतन्ते अन्यतो विषुरूपे अहनेद्यौरिवासी विश्वाहि माया अवशिस्वधावः भद्राते पूषन्निहरातिरस्त्विति नात्र भुवनं न पूषा न पशवः नादित्यः संवत्सर एव प्रत्यक्षेण प्रियतमं विद्यातु एतद्वै संवत्सरस्य प्रियतमगुं रूपं योऽस्य महानद्दवत्पश्यमानो भवति इदं पुण्यं कुरुष्वेति तमाहरणं दद्यात् साकञ्जानागुं सप्तधमाकुरेकं सप्तधमाहुरेकजं षडुध्यमार्षयो देवजा इति तेषामिष्टानि विहितानि धामसः स्तात्रैरेजन्ते विकृतानि रूपचः कोऽनुवर्या अमेधितः सखा सखायमब्रवीतु जहाको अस्मदीशते यस्तित्याजिसखिविदगुं सखायं न तस्य वाच्यपि भागो अस्ति यदीगुं शृणोत्यलकगुं शृणोति न हि प्रवेदसुकृतस्य पन्थामिति ऋतुर्ऋतुनानुध्यमानः विननादाभितावः षष्ठ्यत्रिगुंशकावल्गाः शुक्लकृष्णौ सारागवस्त्रैर्जलदक्षः वसन्तो वसुभिः सह संवत्सरस्य सवितुः प्रैषकृत्प्रथमस्मृतः अमूनादयतेत्यन्यान् अमोघश्च परिरक्षतः एतावाच प्रयुज्यन्ते यत्रैतदुपदृश्यते एतदेव विजानीयात् प्रमाणं कालपर्यये विशेषणं तु वक्ष्यामः ऋतूनान्तन्निबोधताम् शुक्लवासा रुद्रगणः ग्रीष्मेण वर्तते सः निजहन् पृथिवीगुं सर्वां ज्योतिषा आप्रथिख्येन सह विश्वरूपा निवासागुंसि आदित्यानान्निबोधत संवत्सरीरं कर्मफलं वरुषाभिर्ददतागुं सः अदुःखो दुःखचक्षुरिव तद्मापीतैव दृश्यते शीतेन आव्यदयन्निव रुरुदक्षयव दृश्यते ह्लादयते ज्वलतश्चैव श्याम्यतश्चास्य चक्षुषे या वै प्रजा भृग्गुष्यन्ते संवत्सरात्ता भृग्गुष्यन्ते या प्रतितिष्ठन्ते संवत्सरेता प्रतितिष्ठन्ते वर्षाभ्य इत्यर्थः
अक्षिदुःखोऽत्यतस्यैव विप्रसन्ने कनीनिके आङ्ते चाद्घनन्नास्ति ऋभूण आन्तन्निबोधत कनकावानिवासा पुंसि अहतानि बोधत अन्नमसृणीतवृजिमीत अहं वो जीवनप्रदः एतावाच प्रयुज्यन्ते शरद्यत्रोपदुष्यते अभिधोन्वन्तो विघ्नन्त इव वातवन्तो मरुद्गणाः अमुतो जेतुमिषुमुखमिव सन्नद्दाः सहददृशेः अपस्त्वस्तैर्वस्तिवर्णैरिव विशिकासक्कवर्दिनः अक्रुद्धस्य योऽस्यमानस्य क्रुद्धस्येव लोहिनी हेमतच्चक्षुषै विद्यातु अक्ष्णयोः क्षिपणोरिव दुर्भिक्षन्तेव लोकेषु मनुनामुदकं गृहे एतावाच प्रयुत्प्रवदन्ति वैदितो यान्ति सैशिरीहिता अग्निपवमाना अन्वैक्षत इह जीविकामपरिपश्यन् तस्यैषा भवति इहेह वस्वतपसः मरुतः सूर्यत्वजः शर्मसप्रथा आवृणे अतिताम्रानिवासा गुंसि अस्ति वज्रिशतग्नि च विश्वे देवा विप्रहरन्ति अग्निजिह्वा असश्चत नैव देवो न मत्यता न वारुं नैव देवो न मत्यः न राजा वरुणो विभुः नाग्निर्नेन्द्रो न पवमानः मातृः कच्चन विद्यते दिव्यस्यैकादनुरात्निः पृथिव्यामपराश्रिता तस्येन्द्रो वम्रिरूपेण धनुर्ज्यामशिनः स्वयं तदिन्द्रधनुरित्यज्यम् अभ्रवर्णेषु चक्षते ये तदेव शय्योर्भारस्पत्यस्य ये तद्रुद्रस्य धनुः रुद्रस्य त्वेव धनुरात्निः शिरवुत्तिपेशा सप्रवर्ग्योपवति तस्माद्यः सप्रवर्गेण यज्ञेन यजते रुद्रस्य सचिरप्रददाति नैनगुं रुद्र आरुको भवति एवं वेद अत्योर्ध्वाक्षोतिरश्चातु शिशिरप्रदुष्यते नैव रूपन्नवासा गुंसी न चक्षुप्रतिदृश्यते अन्योन्यन्तु न यज्ञस्रातः सतः तद्देवलक्षणं लोहितोऽग्निशाशीर्ष्णिः सूर्यस्योदयनं प्रति त्वं करोषिण्यञ्जलिकां त्वं करोषि निजानुकामेऽन्यञ्जलिका अमीवाचमुपासतामिति तस्मै सर्वऋतवो नमन्ते मर्यादाकरत्वात् प्रपुरोधां ब्राह्मण आप्नोति एवं वेद सकलु संवत्सर एतैः सेनानीभिः सह इन्द्राय सर्वान् कामानपि वहति सद्रप्सः तस्यैषा भवति अवध्रप्सो अगुं सुमतिमतिष्ठतु ह्यानकृष्णो अवद्रप्सो अगुं सुमतिमतिष्ठतु ह्यानकृष्णो दशभिस्सहस्रैः आवर्तमिन्दः सच्चाधमन्तम् उपस्नुहितं नृमणामदद्रामिति एतयैवेन्द्रस्सलावृक्षा सह आसुरान् परिवृश्यति पृथिव्यगुं सुमति तामन्ववस्थितः संवत्सरो दिवञ्चा नैवं विदुषाचार्या अन्ते वासिनो अन्योन्यस्मै दृह्यातां यो दृह्यति प्रस्यते स्वर्गाल्लोकात् इत्लुतुमण्डलानि सूर्यमण्डलान्याख्यायिकाः अदवोद्वगुं सनिर्वचनाः आरोघो प्राजपतङ्गः स्वर्णरो ज्योतिषीमान् विभासः ते अस्मै सर्वे दिवमातपन्ते ऊर्जन्तुहाना अनपस्फुरन्त इति कश्यपोष्टमः समहामेरुन्न जहाति तस्यैषा भवति यत्ते शिल्तङ्कस्य परोचनावतु इन्द्रियावत् पुष्कलं चित्रभानु यस्मिन् सूर्या अर्पिता सप्तसाकम् तस्मिन् राजानमधिविश्रयेममिति ते अस्मै सर्वे कश्यपा ज्योतिर्लभन्ते तान् सोमः कश्यपादधिनिर्धमति प्रस्ताकर्मकृति वैवं प्राणो जीवानीन्द्रियजीवानि सप्तशीर्षण्या प्राणाः सूर्या इत्याचार्याः अपश्यमहमेधाः सप्तसूर्यानिति पञ्चकर्णो वास्यायनः सप्तकर्णश्च प्लाक्षिः आनुश्रिविक एव नौकस्यप इति उभौ वेद इति न हि सेकुविमहामेरुं गन्तुम् अपश्यमहमेधः सूर्यमण्डलं परिवर्तमानं गार्ह्यप्राणत्रातः गच्छन्तमहामेरुं एकञ्च जहदं भ्राजप्रपतङ्गानिहने तिष्ठन्नातपन्ति तस्मादिह तप्त्रितपाः अमुत्रेतरे तस्मादिह तप्त्रितपाः तेषामेषा भवति सप्तसूर्या दिवमनुप्रविष्टाः तानन्वेति पतिविरदक्षिणावान् ते अस्मै सर्वे घृतमातपन्ते ऊर्जन्दुहाना अनपस्फुरन्त इति सप्तद्विजः सूर्या इत्याचार्याः तेषामेषा भवति सप्तदिशो नानासूर्याः सप्तदिशो नानासूर्याः सप्तहोताररुद्विजः देवा आदित्याये सप्त देवे सोमाभिरक्षण इति तदप्याम्नायः अधिग्भ्राजऋतून् करोति
एतयैवावृता सहस्रसूर्यताय इति वै सम्पायिनः तस्यैषा भवति यद्ध्यावयन्द्रते शतगुं शतं भूमिः तस्युः नत्वा वज्रन् सहस्रगुं सूर्याः अनुनजातमष्टरोदसे इति नानालिङ्गत्वादृतूनां नानासूर्यत्तम् अष्टौ तु व्यवसिताहिति सूर्यमण्डलान्यष्टातवोर्धं तेषामेषा भवति चित्रं देवानामुदगादनेक्षं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राध्या वा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्तस्तु षश्चेति क्वेदमभ्रन्निविशते क्वायगुं संवत्सरो मितः क्वाह क्वेयं देवरात्रि क्वमासा ऋतवस्त्रिताः अर्धमासा मुहूर्ताः निमेषास्तुटिभिः सह क्वेमा आपो निविशन्ते यदितो यान्ति सम्प्रति काला अप्सु निविशन्ते आपः सूर्ये समाहिताः अभ्राण्यपप्रपद्यन्ते विद्युत्सूर्ये समाहिता अनवर्णे इमे भूमि इयञ्चासौ शरोदसी किग्गुसूत्रान्तराभूतम् येनेमे विदृते उभे विष्णुना विदृते भूमि इति वत्सस्य वेदना इरावती धेनुमतिः भूतं सूयवसनी मनुषे वदस्ये व्यष्टब्ना द्रोदसी विष्णवेते दाधर्धपृथिवीमवितो मयूकैः किं तद्विष्णोर्बलमाहुः का दीप्तिः किं परायं एको यद्दारयद्देवः रेजति रोधसी उभे वाताद्विष्णोर्बलमाहुः अक्षरा आद्दीप्तिरुच्यते त्रिपदाद्दारयद्देवः यद्विष्णोरेकमुत्तमम् अग्नयो वायवश्चैव ये तदस्य परायणं पृच्छामि त्वा परं मृत्युम् ओमं मध्यमं चतुं लोकं च पुण्यपापाणाम् ये तत्पृच्छामि सम्प्रति अमुमाहुः परं मृत्युं पवमानं तु मध्यमम् अग्निरेवावमो मृत्युः चन्द्रमाश्चतुरुच्यते अनाभोगाः परं मृत्युं पापा सह्यन्ति सर्वदा आभोगास्त्येव सह्यन्ति यत्र पुण्यकृतो जनाः ततो मध्यममायन्ति चतुमग्निं च सम्प्रति पृच्छामि त्वा पापकृतः यत्र यातयते यमहं त्वन्नस्तद्ब्रह्मन् प्रब्रूहि यदि वेत्तासतो गृहान् कस्यपादिदिताः सूर्याः पापानि गन्ति सर्वदा रोदस्योरन्तरदेशेषु तत्र न्यस्यन्ते वासवैः ते शरीरा प्रपद्यन्ते यथा पुण्यस्य कर्मणः अपान्यपादकेशसः तत्र ते योनिजा जनाः मृत्वा पुनर्मृत्युमापद्यन्ते अद्यमानाः स्वकर्मभिः अशातिकाकृमय इव ततः पूयन्ते वासवैः अपैतं मृत्युञ्जयति एवं वेद सकल्वैवं यद्ब्राह्मणः दीर्घश्रुत्तमो भवति कस्य पश्यातिथि सिद्धगमनः तस्यैषा भवति आयस्मिन् सप्तवासवाः रोहन्ति पूर्व्यारुहः ऋषिर्हदीर्घश्रुत्तमः इन्द्रस्य घर्मो अदितिरिति कस्य पप्पस्य को भवति यः सर्वं परिपश्यतीति सौक्ष्म्यातु अदाग्नेरष्टपुरुषस्य तस्यैषा भवति अग्नेन यसुपताराये अस्मान् विश्वानि देववयुनानि विद्वान् योद्युस्मज्जुहुराणमेनः भूयिष्ठान्ते नमवृत्तिं विदेमेति अग्निश्च जातवेदाश्च सहोजा अचिरा प्रभुः वैश्वानरो नद्यापाश्च पङ्क्तिराधाश्च सप्तमः विसर्पेवाष्टमोऽग्नीनाम् एतेष्टौ वसवः क्षिता इति यदद्वेवाग्नेरश्चिर्वर्णविशेषाः नीलाचिश्च पीतकाश्चिश्चेति अथवायोरेकादशपुरुषस्यैकादशस्त्रीकस्यापभ्राजमाणा व्यवधाताः याश्च वासुकि वैद्युताः रजता परुषा श्यामाः कपिला अतिलोहिताः ऊर्ध्वा अवतन्ताश्च वैद्युत इत्येकादश नैनं वैदतो हि नस्ति एवं वेद सहोवाच व्यासपाराशर्यः विद्युद्वदमेवाहं मृत्युमयीच्छमिति नत्वकामगुं हन्ति य एवं वेद अथ गन्धर्वगणाः स्वानभ्राटु अङ्गारिर्बम्भारिः अस्तस्सु हस्तः कृशानुर्विश्वावसुः मूर्धन्वान् सूर्यवच्चाः कुतरित्येकादश गन्धर्वगणाः देवाश्च महादेवाः रश्मयश्च देवागरगिरः नैनं गरोहि नस्ति एवं वेद गौरीमायशिराणि तक्षति एकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूषी सहस्राक्षरा परमे व्योमन्निति वाचो विशेषणम् अधनिगतव्याख्याताः ताननुक्रमिष्यामः वराहवस्वतपसः विद्युन्महसो धूपयः स्वापयो गृहमेधाश्चेत्येते ये चेमे
वेचेमेशिमि विद्विषः ये चेमेशिमि विद्विषः पर्जन्याः सप्त पृथिवीमपि वर्षन्ते वृष्टिभिरिति ये तयैव विभक्तिविपरीताः सप्तभिर्वातैरुदीरिताः अमूल्लोकानपि वर्षन्ते तेषामेषा भवति समानमेतदुदकम् उच्चैत्यवचाहभिः भूमिं पर्जन्या जिन्वन्ति दिवं जिन्वन्त्यग्नय इति यदक्षरं भूतकृतं विश्वे देवा उपासते महर्षिमस्य गोप्तारं जमदग्निमकुर्मता जमदग्निराप्यायते छन्दोभिश्चतुरुत्तरैः राज्ञः सोमश्चतुप्तासः ब्रह्मणा वीर्यावता शिवान प्रदिशो दिशः तच्चयोरावृणीमहे गातुयज्ञाय गातुयज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्तु द्विपदे चतुष्पदे सोमपा असोमपा इति निगतव्याख्याताः सहस्रवृदयं भूमिः परं व्योम सहस्रवृतौ अश्विना भुज्योना सत्या विश्वस्य जगतस्पति जाया भूमिपतिर्योमा मिथुनन्ता अतुर्यदुः पुत्रो बृहस्पतिरुद्रः शरमा इति स्त्रीपं शुक्रं वा मन्यद्यजतं वा मन्यतु विश्वरूपे अहनीध्यौरिवस्तः विश्वाहि माया अवदस्वदावन्तो भद्रा वा आं पोषणा विहरातिरस्तु वासात्यौ चित्रौ जगतो निदानौ द्या वा भूमि शरदस्सकुं सकायौ तावस्विना रासवा स्वाहवं मे सुवस्पति आगतगुं सूर्यया सह दिग्रोहभुज्युमस्विनोदमेघेरयिन्न कश्चिन्ममृवाम् अवाहाम् तमोहतुर्नौभिरा आत्मन्वतेभिः अन्तरिक्षप्रतिरबोधकाभिः तिस्रः क्षपस्त्रिरः तिव्रजद्भिः नासत्या भुज्युमुहतु पतङ्गैः समुद्रस्य तन्वन्नार्द्रस्य पारे त्रिवीरदैः शतपद्दिषडस्वैः सवितारं वितन्वन्तम् अनुबध्नादि शाम्बरः आपपौरुषं वरश्चैव सवितारे वसो भवतु त्रिगुं सुतृप्तं विदित्वैव बहुसोमगिरं वसि अन्वेदुग्रोवक्रियान्तम् आयसोयान् सोमतृप्सुषु ससङ्ग्रामस्तमोद्योत्योतः वाचोघापिपाति ततो तदग्गोभिस्तवात्येत्यन्ये रक्षानन्विताश्च ये अन्वेति प्रवृत्त्यास्तः एवमेतौस्तो अश्विनाम् ते एतेद्युपृथिव्योः अहरहर्गर्भं दधाते तयोरेतौ वत्सा वहोरात्रे पृथिव्या अहः दिवो रात्रिः ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ अग्निश्चादित्यश्च रात्रेर्वत्सः श्वेत आदित्यः अन्योऽग्निः ताम्रो अरुणः ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ पुत्रश्च वैद्युतश्च अग्नेर्वृत्रः वैद्युत आदित्यस्य ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ उष्माशनिहारश्च वत्रस्योष्मा वैद्युतस्य निहारः तौ तावेव प्रतिपद्येते सेयगुं रात्रिगर्भिणी पुत्रेण संवसति तस्या वा एतदुल्बणं यद्रात्रौ रश्मयः यदा गोर्गर्भिण्या उल्बणं एवमेतस्या उल्बणं प्रजयिष्णुप्रजया पशुभिश्च भवति य एवं वेद एतमुद्यन्तमपि यन्तं चेति आदित्यपुण्यस्य वत्सः आधादपवित्राङ्गिरसः पवित्रवन्तः परिवाजमासते पितैषां प्रत्नो अभिरक्षति व्रतं महस्समुद्रं वरुणस्तिरोधदे धीरा इच्छे गुरुधनुरेश्वारभं पवित्रन्ते विततं ब्रह्मणस्पते प्रभुर्गात्राणि पर्येषि विश्वतः अतप्ततनोर्नतधामो अश्नुते श्रुता स यद्वहन्तस्तः समासता ब्रह्मादेवानाम् असतः सद्येततक्षुः ऋषयः सप्त्रात्रिश्च यतो सर्वे त्रयो अगस्त्यश्च नक्षत्रैः सङ्कृतो वसन्नो अध सवितस्यावासवस्यावर्तिकामस्याम् अमीयरुक्षाणि हिता स उच्चा नक्तं ददृश्ये कृहचिद्दिवेयुः अदब्धानि वरुणस्य व्रतानि विशिकाशश्चन्द्रमाम् विशाखश्चन्द्रमा नक्षत्रमेति तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयातु तत्सवितुर्वरुणीमहे वयं देवस्य भोजनं श्रेष्ठगुं सर्वधा तमं तुरम्भगस्य धीमहि अपागोहत सवितातृभीनु सर्वान् दिवो अन्धसः नक्तन्तान्यभवन्दृशे अस्त्वस्ना सम्भविष्यामः नाम नामैव नाम मे
न पुगुंसकुम्पुमाग्यस्त्रस्मिस्तावरोऽस्म्यतजङ्गमः यजे यक्षिष्टा ये च मया भूतान्ययक्षता पसवो मम भूतानि अनुबन्ध्योऽस्म्यहं विभुः स्त्रियः सतीः तावुमे पुगुंस आहुः पश्य दक्षन्वान्नविचेतदन्दः कविर्यपुत्रः स इमाचिकेतां यस्ताविजानात् सवितुप्यता स तु अन्धो मणिमविन्धतु तमनङ्गुलिरावयतु अग्रीव प्रत्यमुञ्चतु तमजिह्वा असश्चताम् ऊर्ध्वमूलमवाक्चाकं वृक्षय्यो वेद सम्प्रति न स जातु जनः सद्धध्यातो मृत्युर्मामारयादितिः अहितगुं मृदितं गीतं वीणापनपराहितं मृतं जीवं च यत्किञ्चित् अङ्गानि स्नेव विद्यतु अतृष्यग्गुतृष्यध्यायतु अस्माज्जाता मे मिदुचरन्नो पुत्रो निवृत्त्या वै देहः अचेता यश्च चेतनः सतं मणिमविन्दतु सोऽनङ्गुलिरावयतु सोऽग्रीवप्रत्यमुञ्चतु सोजिह्वो असश्चत नैतमृषन्विदित्वा नगरं प्रविशेतु यदि प्रविशेतु मिथौ चरित्वा प्रविशेतु तत्सम्भवस्य व्रतम् आतमग्ने वदन्तिष्ठ एकाश्वमेकयोजनम् एकचक्रमेकधुरं वा तद्राजिगतिं विभो नरिष्यति न व्यधते नास्याक्षो यातु सज्जति यच्वेतान् रोहितागुश्चाग्नेः हृदे युक्त्वादितिष्ठति एकया शदशविश्च स्वभूते द्वाभ्यामिष्टये विगुंसत्या च तसभिश्च वहसे त्रिगुंसता च नियुद्धिर्वाय विहता विमुञ्च आतनुष्व प्रतनुष्व बुद्धमादमसन्धमा आदित्ये चन्द्रवर्णानां गर्भमादेहि यः पुमान् इतः सिक्तगुं सूर्यगतं चन्द्रमसेरसङ्कृधि वाराजञ्जनयाग्रेऽग्निं ययेको रुद्रमुच्यते असङ्ख्याता सहस्राणि स्मर्यते न च दृश्यते एवमेतन्निबोधत आमन्द्रैरिन्द्रहरिभिः याहि मयूररोमभिः मात्वा केचिन्नये मुरिन्नपाशिनः ददन्वेवता इहि मामन्द्रैरिन्द्रहरिभिः यामि मयूररोमभिः मामा केचिन्नये मुरिन्नपाशिनः निदन्वेवता इमीम् अणुभिश्च महद्भिश्च निगृह्स्वैरसमायुतैः कालैर्हरित्वमापन्नैः इन्द्रायाहि सहस्रयुगु अग्निर्विभ्राष्टिवसनः वायुस्वेतसिकदृकः संवत्सरो विषुवर्णैः नित्यास्तेऽनुचरास्तव सुब्रह्मण्योऽगुं सुब्रह्मण्यो इन्द्रागश्च हरिवागश्च मेधातिदेः मेषवृषणस्वस्य मेने गौरावस्कन्दिन्नहल्यायै जारां कौशिकब्राह्मणगौतमब्रुवार अरुणाम् कौशिकब्राह्मणगौतमब्रुवाणा अरुणास्वायिहा गताः वसवपृदिवीक्षितः अष्टौ दिग्भासोऽग्नयः अग्निश्च जातवेदाश्चेत्येते ताम्रास्वास्ताम्ररदाः ताम्रवर्णास्तदासिताः दण्डहस्ताः कादग्धतः इतो रुद्राः पराङ्गताः उक्तगस्तानं प्रमाणं च पुरहिता बृहस्पतिश्च सविता च विश्वरूपैरिहागताम् हृदेनोदकवर्त्मना अप्सुसा इति तद्वयोः भुक्तो वेशो वासागुंस च कालावयवानामृतप्रतेज्या वासात्या इत्यस्विनोः कोऽन्तरिक्षे शब्दं करोतीति वासिष्ठो रोहिणोमि वागुंसां चक्रे तस्यैषा भवति वास्रेव विद्युतिति ब्रह्मण उदरनमसि ब्रह्मण उदीर्णमसि ब्रह्मण आस्तरणमसि ब्रह्मण उपस्तरणमसि अष्टयोनीमष्टपुत्राम् अष्टपत्नीमिमां महीम् अहं वेदनमे मृत्युः न च मृत्युरगाहरतु अष्टयोऽन्यष्टपुत्रम् अष्टपदिदमन्तरिक्षम् अहं वेदनमे मृत्युः न च मृत्युरगाहरतु अष्टयोनीमष्टपुत्राम् अष्टपत्नीममून् दिवम् अहं वेदनमे मृत्युः न च मृत्युरगाहरतु सुत्रामाणं महीमूषु अदितिर्द्यौरदितिरन्तरिक्षम् अदितिर्मासातपिशम् अदितिर्माता स पिता सम् अदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिपञ्चजनाः अदितिर्जातमदितिर्जनित्वम् अष्टौ पुत्रासो अदितेः ये जातास्तन्वपरि देवामुपप्रै सप्तभिः परामार्ताण्डमास्यतु सप्तविपुत्रैरदितिः उपप्रैत्पूर्यं युगं प्रजायै मृत्यवे ततु परामार्ताण्डमाभरदिति ताननुक्रमिष्यामः मित्रश्च वरुणश्च धाता च आर्यमा च अगुंसश्च भगश्च इन्द्रश्च विवस्वाग्गुश्चेत्येते हिरण्यगर्भो हगुंसः सुशिषतो ब्रह्मजज्ञानं तदित्पदमिति गर्भप्राजापत्यः अधपुरुषः सप्तपुरुषः
योऽसौ तपन्नुदेति स सर्वेषां भूतानां प्राणानादायो देति मामे प्रजायामापसूनां मम प्राणानादायो दगाः असौ योऽस्तमेति स सर्वेषां भूतानां प्राणानादायास्तमेति मामे प्रजायामापसूनां मम प्राणानादायास्तङ्गाः असौ य आपूर्यति स सर्वेषां भूतानां प्राणैरापूर्यति मामे प्रजायामापसूनां मम प्राणैरापूरिष्टाः असौ योपक्षीयति स सर्वेषां भूतानां प्राणैरपक्षीयति मामे प्रजायामापसूनां मम प्राणैरपक्षेष्टाः अमूलनक्षत्राणि सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति स्वसर्पन्ति च मामे प्रजायामापसूनां माम प्राणैरपप्रसृपतमसृपत इमे मासाश्चार्धमासाश्च सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति स्वसर्पन्ति च मामे प्रजायामापसूनां माम प्राणैरपप्रसृपतमसृपत मम प्राणैरपप्रसृपतमसृपत इम ऋतवः सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति स्वसर्पन्ति च मामे प्रजायामापसूनां मम प्राणैरपप्रसृपतमसृपत अयगुं संवत्सरः सर्वेषां भूतानां प्राणैरपप्रसर्पति स्वसर्पति च मामे प्रजायामापसूनां मम प्राणैरपप्रसृपतमसृप मम प्राणैरपप्रसृपमसृप इदमहः सर्वेषां भूतानां प्राणैरपप्रसर्पति स्वसर्पति च मामे प्रजायामापसूनां मम प्राणैरपप्रसृपमसृप इयगुं रात्रिः सर्वेषां भूतानां प्राणैरपप्रसर्पति स्वसर्पति च मामे प्रजायामापसूनां मम प्राणैरपप्रसृपमसृप ॐ भूर्भुवस्वः एतद्वो मिथुनं मानो मिथुनगुं रेढ्वम् अदादित्यस्याष्टपुरुषस्य वसूनामादित्यानागस्थाने स्वतेः साभानि रुद्राणामादित्यानागस्थाने स्वतेः साभानि आदित्यानामादित्यानागस्थाने स्वतेः साभानि सतागुं सत्यानाम् आदित्यानागस्थाने स्वतेः साभानि अविधोन्वतामविघ्नतां वातवतां मरुताम् आदित्यानागस्थाने स्वतेः साभानि ऋभूनामादित्यानागस्थाने स्वतेः साभानि विश्वेशान् देवानाम् आदित्यानागस्थाने स्वतेः साभानि संवत्सरस्य सवितुः अधिसवम् आदित्यस्य स्थाने स्वतेः साभानि ॐ भूर्भुवस्वः रश्मयो वो मिथुनं मानो मिथुनगुं रेढ्वम् आरोगस्य स्थाने स्वतेः साभानि भ्राजस्य स्थाने स्वतेः साभानि पर्रस्य स्थाने स्वतेः साभानि पतङ्गस्य स्थाने स्वतेः साभानि स्वर्णरस्य स्थाने स्वतेः साभानि ज्योतिषीमतस्य स्थाने स्वतेः साभानि विवासस्य स्थाने स्वतेः साभानि कश्यपस्य स्थाने स्वतेः साभानि ॐ भूर्भुवस्वः आपो वो मिथुनं मानो मिथुनगुं रेढ्वम् अथ वायोरेकादशपुरुषस्यैकादशस्त्रीकस्यापभ्राजमानानागुं रुद्राणागुस्थाने स्वतेः साभानि विवतानागुं रुद्राणागुस्थाने स्वतेः साभानि वासुकि वैदितानागुं रुद्राणागस्थाने स्वतेः साभानि रजतानागुं रुद्राणागस्थाने स्वतेः साभानि परुषाणागुं रुद्राणागस्थाने स्वतेः साभानि श्यामानागुं रुद्राणागस्थाने स्वतेः साभानि कपिलानागुं रुद्राणागस्थाने स्वतेः साभानि अतिलोहितानागुं रुद्राणागस्थाने स्वतेः साभानि ऊर्ध्वानागुं रुद्राणागस्थाने स्वतेः साभानि औपतन्तानागुं रुद्राणागस्थाने स्वतेः साभानि वैदितानागुं रुद्राणागस्थाने स्वतेः साभानि पभ्राजमानीनागुं रुद्राणीनागस्थाने स्वतेः साभानि विवदातीनागुं रुद्राणीनागस्थाने स्वतेः साभानि वार्षिकी वैद्यतीनागुं रुद्राणीनागस्थाने स्वतेः साभानि रजतानागुं रुद्राणीनागस्थाने स्वतेः साभानि परुषाणागुं रुद्राणीनागस्थाने स्वतेः साभानि श्यामानागुं रुद्राणीनागस्थाने स्वतेः साभानि कपिलानागुं रुद्राणीनागस्थाने स्वतेः साभानि अतिलोहितीनागुं रुद्राणीनागस्थाने स्वतेः साभानि ऊर्ध्वानागुं रुद्राणीनागस्थाने स्वतेः साभानि औपतन्तीनागुं रुद्राणीनागस्थाने स्वतेः साभानि वैदितीनागुं रुद्राणीनागस्थाने स्वतेः साभानि ॐ भूर्भुवस्वः रूपाणि वो मिथुनं मानो मिथुनगुं रेढ्वम् अदाग्नेरष्टपुरुषस्य अग्ने पूर्वदिश्यस्य स्थाने स्वतेः साभानि जातवेदस उपदिश्यस्य स्थाने स्वतेः साभानि सहोजसो दक्षिणदिश्यस्य स्थाने स्वतेः साभानि अजिरा प्रभवदिश्यस्य स्थाने स्वतेः साभानि
वैश्वानरस्यापरदिस्यस्य स्थाने स्वते साभाणी नर्यापसोपदिस्यस्य स्थाने स्वते साभाणी पङ्क्तिराधसवदग्दिस्यस्य स्थाने स्वते साभाणी विसर्पिन उपदिस्यस्य स्थाने स्वते साभाणी ॐ भूर्भुवस्वः दिशो वो मिथुनं मानो मिथुनगुं रेढ्वम् दक्षिणपूर्वस्यां दिशि विसर्पी नरकः तस्मान्न परिपाहि दक्षिणापरस्यां दिश्च विसर्पी नरकः तस्मान्न परिपाहि उत्तरपूर्वस्यां दिशि विषादी नरकः तस्मान्न परिपाहि उत्तरपरस्यां दिश्च विषादी नरकः तस्मान्न परिपाहि आयस्मिन् सप्तवासवा इन्द्रियाणि च तक्रतविद्येते इन्द्रघोषावो वसुभिपुरस्तादुपधदतां मनोजवसोऽप्यपितृभिर्दक्षिणतोपदतां मनोजवसोऽप्यपितृभिर्दक्षिणत उपददतां प्रचेतावो रूपैं पचेतावो रुद्रै पश्चादुपददतां विश्वकर्माव आदित्यैरुत्तरत उपददतां त्वष्टावो रूपैरुपरिष्ठादुपददतां संज्ञानं वः पश्चादितिम् आदित्यः सर्वोऽग्निपृथिव्यां वायुरन्तरिक्षे सूर्यो दिवि चन्द्रमा दिक्षु नक्षत्राणि स्वलोके ये वा ह्यग्ने ये वा हि वायो ये वा हि इन्द्र ये वा हि पूषन्नु ये वा हि देवा आपमापामपः सर्वाः अस्मादस्मादितो मतः अग्निर्वायुश्च सूर्यश्च सह संचस्करड्डया वायुवस्वारश्मिपतयः मरीचात्मानो अद्रुहः देवेर्भुवनसुवरीः पुत्रवत्वायमे सुता महानाम्निर्महामानाः महसो महसस्वः देवी पर्जन्यसुवरीः पुत्रवत्वायमे सुता अपास्नुष्टिमपारक्षः अपास्नुष्टिमपारगम् अपा आघ्रामपचावर्तिम् अपदेवीरितो हिता वज्रं देवी रचिता गुश्चा भुवनं देवसुवरीः आदित्यानदितिं देवीं योनिनोऽध्वमुदीशतां भद्रं कर्णे विशृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुभागं सस्तनूभिः विसेम देवहितैयदायुः स्वस्ति न इन्द्रो वृद्धस्य वाहम् स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु केतवो अरुणासश्चार्षयो वातरशनाः प्रतिष्ठागुं सतदाहि समाहितासो सहस्रधायसं शिवानस्यन्तमा भवन्तु दिव्या आपवोषधयः सुमृडीका सरस्वती मातेव्योमसन्दृशी योपां पुष्पं वेदा पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति एवं वेदा योपामायतनं वेदा आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति यो अग्नेरायतनं वेदा आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति एवं वेदा योपामायतनं वेदा आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेदा आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेदा योपामायतनं वेदा आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपत आयतनं वेदा आयतनवान् भवति आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति एवं वेदा योपामायतनं वेदा आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेदा आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति एवं वेदा योपामायतनं वेदा आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेदा आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेदा योपामायतनं वेदा आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेदा आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेदा योपामायतनं वेदा आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेदा आयतनवान् भवति आपो वै संवत्सरस्यायतनम्
आयतनवान् भवति एवं वेद योऽप्सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति इमे वै लोका अप्सु प्रतिष्ठिताः तदेशाभ्यनुक्ता अपागुं रसमुदयगुं सन्न सूर्ये शुक्रगुं समावृतम् अपागुं रसस्य यो रसः तं वो गृह्णामि इमे वै लोका अपागुमृतः ते मुस्मिन्नादित्ये समावृताः जानुदग्निमुत्तरवेधीं खात्वा अपां पूरयित्वा गुल्पदग्नं पुष्करपर्णैः पुष्करदण्डैः पुष्करैश्च सग्स्तीर्यां तस्मिन् विहायसेत् अग्निं प्रणीयोपसमाधाय ब्रह्मवादिनो वदन्ति कस्मात् प्रणीतेयमग्निश्चीयते सा प्रणीतेयमप्सुह्ययञ्चीयते असौ भुवनेऽप्यनाहिताग्निरेताः तमवितयेत अभीष्टका उपददाति अग्निहोत्रे दर्शपूर्णमासयोः पशुबन्धे चातुर्मास्येषु अदो आहुः सर्वेषु यज्ञक्रतुश्रुति एतद्दस्म वा आहुस्यण्डिराः कमग्निञ्चुनुते सत्रियमग्निञ्चिन्वाणः कमग्निं संवत्सरं प्रत्यक्षेण कमग्निञ्चिनुते सावित्रमग्निञ्चिन्वाणः अमुमादित्यं प्रत्यक्षेण कमग्निञ्चिनुते नासिकेतमग्निञ्चिन्वाणः प्राणान् प्रत्यक्षेण कमग्निञ्चिनुते चातुर्होत्रियमग्निञ्चिन्वाणः ब्रह्म प्रत्यक्षेण कमग्निञ्चिनुते वैश्वसृजमग्निञ्चिन्वाणः शरीरं प्रत्यक्षेण कमग्निञ्चिनुते उपानुवाक्यमासुमग्निञ्चिन्वाणः इमान् लोकान् प्रत्यक्षेण कमग्निञ्चिनुते यममारुणकेतुकमग्निञ्चिन्वाण इति इममारुणकेतुकमग्निञ्चिन्वाण इति ये वासौ इतश्चामतश्चाविति पाति तमिति यो अग्नेर्मिथूया वेदा मिथुनवान् भवति आपो वा अग्नेर्मिथूयाः मिथुनवान् भवति एवं वेदा आपो वा इदमासंसलिलमेव स प्रजापतिरेकपुष्करपर्णे समभवतु तस्यान्तर्मनसि कामः समवर्गताम् तस्यान्तर्मनसि कामः समवर्तत इदगुं सृजेयमिति तस्माद्यत्पुरुषो मनसा विगच्छति तद्वाचा वदति तत्कर्मणा करोति तदेशाभ्यनुक्ता कामस्तदग्रे समवर्ततादि मनसो रेतप्रथमै यदासीत् सतो बन्धुमसति निरविन्दन् हृदि प्रतिष्या कवयो मनीषेति उपैनं तदुपनमति यत्कामो भवति एवं वेद सतपोतप्यतां सतपस्तप्त्वा शरीरमधूनुता तस्यन्मागुं समासीतु ततोरुणाकेतवो वातरचना ऋषयवदतिष्ठन् ये नखाः ते वैकानसाः ये बालाः ते बालकिल्याः यो रसः सोपाम् अन्तरतः कूर्मं भूतगुं सर्पन्तं तमब्रवीत् मम वैत्मुग्मागुं सा समभूतुं नेत्यब्रवीत् पूर्वमेवाहमिहासमिति तत्पुरुषस्य पुरुषत्वं सहस्रशीर्षा पुरुषं सहस्रशीर्षा पुरुषा सहस्राक्षसहस्रपातं भूत्वोदतिष्ठतु तमब्रवीतु त्वं वै पूर्वगुं समभूः त्वमिदं पूर्वः कुरुष्वेति स यत आदायापः अंजलिना पुरस्तादुपादधातु ये वाह्येवेति तत आदित्यवुदतिष्ठतु सा प्राचीदिकु अदारुणकेतुर्दक्षिणत उपादधातु ये वाह्यग्न इति ततो वा अग्निरुदतिष्ठतु सा दक्षिणादिकु अदारुणकेतुः पश्चादुपादधातु ये वाहि वायो इति ततो वायुरुदतिष्ठतु सा प्रतीचीदिकु अदारुणकेतुरुत्तरत उपादधातु ये वाहीन्द्रेति ततो वा इन्द्रवुदतिष्ठतु सोदीचीदिकु अदारुणकेतुर्मध्य उपादधातु ये वाहि पूषन्निति ततो वै पूषोदतिष्ठतु सेयन्दिकु अदारुणकेतुर्परिष्टादुपादधातु ये वाहि देवा इति ततो देवमनुष्या पितरः गन्धर्वाप्सरसश्चोदतिष्ठन् सोऽर्ध्वाधिकु या विप्रुषो विपरापतन् ताभ्योऽसुरा रक्षागुंसि पिशाचाश्चोदतिष्ठन् तस्मात्ते पराभवन् विप्रभ्यो हि ते समभवन् तदेशाभ्यनुक्ता आपो हयद्बृहतिर्गर्भमायन् दक्षन्धधाना जनयन्ते स्वयंभुं
तत इमेऽद्य सृज्यन्त सर्गाः अद्भ्यो वा इदगुं समभूत् तस्मादिदगुं सर्वं ब्रह्म स्वयं विति तस्मादिदगुं सर्वगुं शिथिलमिवा ध्रुवमिवाभवतु प्रजापतिर्वावततु आत्मनात्मानं विधाय तदेवानुप्राविशतु तदेशाभ्यनुक्ता विधाय लोकान् विधाय भूतानि विधाय सर्वा प्रदिशो दिशश्च प्रजापतिप्रथमजारुतस्य आत्मनात्मानमभिसंविवेशेति सर्वमेवेदमाप्त्वा सर्वमवरुध्यां तदेवानुप्रविशति एवं वेदाम् चतुष्टय्य आपो गृह्णाति चत्वारि वा अपागुं रूपाणि मेघो विद्युतोस्तनयुत्नुर्वृष्टिः तान् वेवा वरुन्धे आतपतिवर्षा गृह्णाति ताः पुरस्तादुपदधाति एता वै ब्रह्मवक्षस्य आपः मुकत एव ब्रह्मवक्षसमवरुन्धे तस्मान्मुकत ब्रह्मवक्षसितरः कोऽप्या गृह्णाति ता दक्षिणत उपदधाति एता वै तेजस्विनीरापः तेज एवास्य दक्षिणतो दधाति तस्माद्दक्षिणोऽर्धस्तेजस्वितरः स्थावरा गृह्णाति ताः पश्चादुपदधाति प्रतिष्ठिता वै स्थावराः पश्चादेव प्रतिष्ठति वहन्तिर्गृह्णाति ता उत्तरत उपदधाति वोजसा वा एता वहन्तीरिवोद्गतिरिव आकूजतीरिव धावन्तीः ओज एवास्योत्तरतो दधाति तस्मादुत्तरोद्धवोजस्वितरः सम्भार्या गृह्णाति तामद्य उपदधाति इयं वै सम्भार्याः अस्यामेव प्रतिष्ठति पल्वल्या गृह्णाति ता उपरिष्टादुपादधाति असौ वै पल्वल्याः अमुष्यामेव प्रतिष्ठति दिक्षुपदधाति दिक्षु वा आपः अन्नं वा आपः अद्यो वा अन्नं जायते यदेवाद्योऽन्नं जायते तदवरुन्धे तं वा एतमरुणा केतवो वातरशना ऋषयो चिन्वन्नं तस्मादारुणकेतुकः तदेशाभ्यनुक्ता केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागुंस्य तधाहि समाहितासो सहस्रदाय समितिं शतसश्चैव सहस्रशश्च प्रतिष्ठति ययेतमग्निं चुनुते यवुचैनमेवं वेदाम् जानदग्निमुत्तरवेदें खात्वा अपां पूरयति अपागुं सर्वत्वाय पुष्करपर्णगुं रुक्मं पुरुषमित्युपदधाति तपो वै पुष्करपर्णं सत्ययुगुं सत्यगुं रुक्मः अमृतं पुरुषः एतावद्वा वा अस्ति यावदेततो यावदेवास्ति तदवरुन्धे पूर्णोपदधाति अपामेवमेदमवरुन्धे अदो स्वर्गस्य लोकस्य समष्ट्यै आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सह सञ्चस्करद्यया इति वायुवस्वारश्मिपतयः लोकं पृणच्छिद्रं पृणां यास्त्यस्र परमजाः इन्द्रघोषावो वसुभिरेवाह्येवेति पञ्चशितय उपदधाति पाङ्क्तोऽग्निः यावानेवाग्निः तञ्चिनुते लोकं प्रणया द्वितीयामुपदधाति पञ्चपदा वै विराटु तस्या वा इयं पादः अन्तरिक्षं पादः द्यौ पादः दिशः पादः परोरजा पादः विराज्येव प्रतिष्ठति ययेतमग्निं चिनुते यवुचैनमेवं वेदाम् अग्निं प्रणीयोपसमाधाय तमभितयेत अभीष्टका उपदधाति अग्निहोत्रे दर्शपूर्णमासयोः पशुबन्धे चातुर्मास्येषु अदो आहुः सर्वेषु यज्ञक्रतुस्विति अदहस्माहारुणस्वायम्भुवः सावित्रसर्वोऽग्निरित्यनुषङ्गं मन्यामहे नाना वा एतेषां वीर्याणि कमग्निं चुनुते सत्रियमग्निं चिन्वाणः कमग्निं चुनुते सावित्रमग्निं चिन्वाणः कमग्निं चुनुते नासिकेतमग्निं चिन्वाणः कमग्निं चुनुते चातुर्होत्र्यमग्निं चिन्वाणः कमग्निं चुनुते वैश्वसुजमग्निं चिन्वाणः कमग्निं चुनुते उपानुवाक्यमासुमग्निं चिन्वाणः कमग्निं चुनुते यममारुणकेतुकमग्निं चिन्वाण इति वृषा वा अग्निः वृषाणो सग्गुस्पालयेत् हन्येतास्य यज्ञः तस्मान्नानुषज्यः सोत्तरवेदिषु क्रतुचिन्वीताम् उत्तरवेद्या यज्ञश्चीयते प्रजाकामश्चिन्वीतां प्राजापत्यो वा येषो अग्निः प्राजापत्या प्रजाः प्रजावान् भवति एवं वेद पशुकामश्चिन्वीतां
संज्ञानं वा ये तत्पशूनां यदापः पशूनामेव संज्ञानेऽग्निञ्चुनुते पशुमान् भवति एवं वेद वृष्टिकामश्चिन्वीता आपो वै वृष्टिः पर्जन्यो वर्षको भवति एवं वेद आमयावी चिन्वीताम् आपो वै भेषजं भेषजमेवास्मै करोति सर्वमायुरेति अविसर्गश्चिन्वीता वज्रो वा आपः वज्रमेव भ्रातृव्येभ्यः प्रहरति शृणुत येनं तेजस्कामो यशस्कामः ब्रह्मवच्चसकामस्वर्गकामश्चिन्वीता एतावद्वा वा अस्ति यावदेततो यावदेवास्ति तदवरुन्धे तस्यैतद्व्रतं वरुषति न धावेत् अमृतं वा आपः अमृतस्यानन्तरित्यै नाप्सुमोत्रपुरीशं कुर्यात् न निष्ठीवेत् न विवसन स्नायात् गुह्यो वा येषो अग्निः एतस्याग्नेरनुतिदाहाय न पुष्करपर्णानि हिरण्यं वा दिदिष्टेत् एतस्याग्नेरनभ्यारोहाय न कूर्मस्या स्नीयातु नोदकस्यागातुकान्येन मोदकानि भवन्ति अगातुका आपः ययेतमग्निं चुनुते यवुचैनमेवं वेद यमानुकं भुवनाशेषधेमा इन्द्रश्च विश्वेश देवाः यज्ञञ्च नस्त्वन्वञ्च प्रजाञ्च आदित्यैरिन्द्रः सह शेषधातु आदित्यैरिन्द्रः स गणो मरुद्भिः अस्माकं भूत्वविता तनूनाम् आप्लवस्व प्रप्लवस्व आण्डीभवजमामुहुः सुखादीन्दुःखनिधनां प्रतिमुञ्चस्व स्वां पुरम् मरीषयस्वायं भुवाः ये शरीराण्यकल्पयन्नो ते ते देहं कल्पयन्तु मा च तेख्यास्मतीरिषतु उत्तिष्ठतमा स्वप्ताम् अग्निमिच्छद्वं भारताः राज्ञः सोमश्च तुप्तासः सूर्येण सयुजोषसः युवासुवासाः अष्टाचक्राणवद्वारां देवानां पूरयोध्या तस्यागुं हिरण्मयकोशः स्वर्गो लोको ज्योतिषावृतः यो वैतां ब्रह्मणो वेद अमृतेनावृतां पुरीं तस्मै ब्रह्म च ब्रह्मा च आयुक्कीर्तिं प्रजां ददुः विभ्राजमाणागुं हरिणीं यशसा सम्परिवृतां पुरगुं हिरण्मयीं ब्रह्मां विवेशा पराजिता पराङ्गेत्यज्या मयि पराङ्गेत्यनासकी इह चामुत्र चान्वेतिं विद्वान् देवासुरानुभयानु यत्कुमारी मन्द्रयते यद्योषिद्यत्प्रतिव्रताम् अरिष्टैयत्किञ्च क्रियते अग्निस्तदनुवेदतीम् असृतासश्रुतासश्च यज्वानो येऽप्ययज्वनः स्वर्यन्तो नापेक्षन्ते इन्द्रमग्निं च ये विदुः सिकताय वसयन्ति रश्मिः समुदीरिताः अस्माल्लोकादमुष्माश्च ऋषिभिरधात् वृष्णिभिः अपेतवेतविषसर्पतातः एतस्तपुराणा ये च नूतनाः अहो बिरद्भिरक्तुभिर्व्यक्तं यमो ददात् वसानमस्मै नृमणन्तु नुपात्पर्यः अकृष्टा ये च कृष्टजाः कुमारीषु कनीनीषु जारिनीषु शये हिताः रेतपीता आण्डपीताः अंगारेषु शये हुताः उभयान् पुत्रपौत्रकान् युवेहं यमराजगानु शतमिन्नु शरदः अदो यद्ब्रह्म विलभं पितॄणां च यमस्य च वरुणस्याश्विनोरग्नेः मरुतां च विहायसां कामप्रयवणं मे अस्तु सह्येवास्मि सनातनः इति नाको ब्रह्मिश्रवो रायोधनं पुत्रो नापो देवीरिहायिताम् विशीर्ष्णीं गुद्रशीर्ष्णीं च अपेतो निरऋतगुं हतः परिबाधगुस्वेतकुक्षं निजगगुं शबलोधरं सतान्वाच्यायया सह अग्नेनासय सन्दृशः ईर्ष्यासो ये बुभुक्षां मन्युं कृत्याञ्च धीधिरे रथेन किगुं सुखावताम् अग्नेनासय सन्दृशः पर्जन्याय प्रगायता द्विवस्पुत्राय मीडुषे स नो यवसमिच्छतो यदं वश पर्जन्याय स्वराजे हृदो अस्त्वन्तरं तद्युयोता मयो भूर्वातो विश्वकृष्टयः सन्त्वस्मे सुपिप्पलावोषधीर्देवगोपाः यो गर्भमोषधीनां गवान् कृणोत्यर्वतां पर्जन्यपुरुषीणाम् पुनर्मामयत्विन्द्रियं पुनरायुः पुनर्भगः पुनर्ब्राह्मणमयितुमा पुनर्द्रविणमयितुमा यन्मेद्यरेद पृथिवीमस्कानुं
यदोषधीरप्यसरद्यदापः इदं तत्पुनराददे दीर्घायुत्वाय वच्चसे यन्मे रेत प्रशिष्यते यन्म आजायते पुनः तेन माममृतं कुरु तेन सुप्रजसं कुरु अद्य स्थिरोधा जाह्यतां तव वैश्रवणः सदा तिरोदेहि सपत्नान्नः ये अपोष्ण्यन्ति केचन त्वाष्ट्रीमायां वै श्रवणः रदगुं सहस्रवन्दुरं पुरश्चक्रगुं सहस्राश्वम् आस्तायायाहिनो बलिं यस्मै भूतानि बलिमावहन्ति धनं गावो अस्ति हिरण्यमस्वानो असामसुमतौ यज्ञि यस्याश्रयं बिभ्रतोन्नमुखीं विराजं सुदस्ने चक्रौञ्चे च मैनागे च महागिरौ शतद्वाट्टारगमन्तां सगुंहार्यन्नगरं तव इति मन्त्राः कल्पोतवोर्ध्वं यदि बलिगुं हरेतु हिरण्यनाभये वितुदये कौबेरायायं बलिः सर्वभूताधिपतये नम इति अथ बलिगुं हृत्वोपतिष्ठेत क्षत्रं क्षत्रं वै श्रवणः ब्राह्मणा वयग्दस्मः नमस्ते अस्तु मामाहिगुंसीः अस्मात् प्रविश्यान्नमद्धीतिम् अतमग्निमादधीता यस्मिन्नेतत्कर्म प्रयुञ्जीता तिरोदा भुवः तिरोदा स्वः तिरोदा भूर्भुवः स्वः सर्वेषां लोकानामाधिपत्ये सीदेतिम् अततमग्निमिन्धीतां यस्मिन्नेतत्कर्म प्रयुञ्जीता तिरोदा भुः स्वाहा तिरोदा भुवः स्वाहा तिरोदा स्वस्वाहा तिरोदा भूर्भुवः स्वस्वाहा यस्मिन्नस्य काले सर्वा आहुतिर्होता भवेयुः अभिब्राह्मणमुखीनाः तस्मिन्नः काले प्रयुञ्जीतां परः सुप्तजनाद्वेपि मास्म प्रमाद्यन्तमाध्यापयेत् सर्वार्धा सिद्ध्यन्ते एवं वेदा क्षुद्यन्यतमजानतां सर्वार्धा न सिद्ध्यन्ते यस्ते विघातुको भ्रातां ममान्तर्हृदये स्थितः तस्मा इममग्रपिण्डं जुहूति समेर्दान्मा विवधीतुं मयि स्वाहा राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः केतवो अरुणासश्च ऋषयो वातरचनाः प्रतिष्ठागुं शतदाहि समाहितासो सहस्रधायसं शिवानस्यन्तमा भवन्तु दिव्या आपवोषधयः सुमृढीका सरस्वती माते व्योमसन्दृशी संवत्सरमेतद्व्रतञ्चरेतु द्वौ वा मासौ नियमः समासेन तस्मिन्नियमविशेषाः त्रिसवणमुदकोपस्पर्शी चतुर्दकालपानमक्षस्यातु अहरहर्वा भैक्षमस्नीयातु औदुम्बरेभिः समिद्भिरग्निं परिचरेतु पुनर्मामैत्विन्द्रियमित्येतेनानुवाकेन उद्धृतपरिपूताभिर्दिक्कार्यं कुर्वीत असञ्चयवानु अग्नये वायवे सूर्याय ब्रह्मणे प्रजापतये चन्द्रमसे नक्षत्रेभ्यः ऋतुभ्यः संवत्सराय वरुणायारुणायेति व्रतहोमाः प्रवर्ग्यवदादेशः अरुणाक्कान्नऋषयः अरण्ये धीरन्न भद्रं कर्णेभिर्दित्वे जपित्वा महानाम्नीविरुदकगं सग्गस्पर्शतमाचार्यो दद्यात् शिवानस्यन्तमेत्योषधीरा लभते सुमृडिकेति भूमिं एवमपवर्गे धेनुर्दक्षिणाकगुं संवासक्षक्षौमम् अन्यद्वा शुक्लं यदा शक्ति वा एवग्स्वाध्याय धर्मेण अरण्ये धीयीत तपस्वी पुण्यो भवति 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 ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः वसेम देवहितैर्यदायुः स्वस्ति न इन्द्रो वृद्धस्य वाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम शान्तिः शान्तिः शान्तिः।